सर्वेभ्यः नमो नमः सुस्सायं च। अद्य किञ्चित् पदार्थविमर्शं कुर्मः। प्रायशः सर्वेषु भारतीयशास्त्रेषु चतुर्था प्रवृत्तिः, सा तु उद्देशः, लक्षणं, परीक्षा, विभागश्चेति। पदार्थप्रतिपादनमुद्देशः पदस्य अर्थः पदार्थः इति पदार्थस्य अर्थः। प्रमितिविषयाः पदार्थाः इति पदार्थलक्षणम्। असाधारणधर्मो लक्षणम् इति लक्षणस्य लक्षणम्। प्रमितिर्नाम अर्थविज्ञानम्। प्रमितिविषयाः पदार्थाः इत्यनेन ज्ञानस्य विषयीभूताः पदार्थाः इत्यर्थ एव अवगन्तुं योग्यः। ज्ञेयत्वादिकं पदार्थसामान्यलक्षणम् इति अपरं लक्षणमपि दृश्यते। पदार्थत्वरूपसामान्येन सप्तधा विभक्तानां तेषां विशिष्यनिर्देशः क्रियते। द्रव्य गुण कर्म सामान्य विशेष समवाय अभावाः सप्त पदार्थाः इति। पदार्थान् सप्तधा विभज्यते। द्रव्यं गुणः कर्म सामान्यं विशेषः समवायः अभावः इति। द्रव्यं द्रव्यं द्रव्यत्वसामान्ययोगी। पृथिव्यादिषु सर्वेषु द्रव्येषु इदं द्रव्यमिति अनुगतप्रतीत्यै हेतुभूतं यद्द्रव्यत्वसामान्यं तेन सह सम्बन्धवत् द्रव्यम्। अथवा चतुर्विंशतिगुणेषु अन्यतमः कोऽपि वर्तते यत्र तद्द्रव्यम्। तदुक्तं गुणवत् समवायिकारणं चेति इति। क्रियागुणवत् समवायिकारणम् इति कणादेन द्रव्यलक्षणमुक्तम्। गमनादिक्रियाणां रूपादिगुणानां च आश्रयभूतं द्रव्यं सदा समवायिकारणमेव भवति। क्रियायाः गुणस्य च द्रव्यादन्यत्र अवस्थितिः न विद्यते। द्रव्यद्वारा एव ते प्रत्यक्षीभवन्ति। यत्समवेदं कारणम् उत्पद्यते तत्समवायिकारणम् इत्यतः समस्तकार्यद्रव्याणाम् उत्पत्तिः द्रव्यमाश्रित्य एव इति द्रव्यस्य समवायिकारणत्वं वस्तुसिद्धम्। द्रव्यत्वजातिमत्वं गुणवत्वं क्रियावत्वं समवायिकारणत्वम् इति लक्षणचतुष्कं द्रव्यस्य दत्तं दृश्यते। तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नवैव। द्रव्याणि नवधा विभज्यते। तानि तु पृथिवी आपः तेजः वायुः आकाशः कालः दिक् आत्मा मनः इति। पृथिवी तत्र गन्धवती पृथिवी सा द्विविधा, नित्या अनित्या च। नित्या परमाणुरूपा अनित्या कार्यरूपा। पुनः त्रिविधा, शरीरेन्द्रियविषयभेदात्। शरीरम् अस्मदादीनाम् इन्द्रियं गन्धग्राहकं घ्राणं नासाग्रवर्ति। विषयः मृत्पाषाणादिः। द्रव्येषु प्रथमतया गणनीया पृथिवी गन्धवती इति विशेषणेन विशिष्यते। पृथिव्यां रूपरसगन्धस्पर्शसङ्ख्यापरिमाणपृथक्त्वसंयोगविभागपरत्व अपरत्व गुरुत्व द्रवत्व संस्काराः 14 गुणाः वर्तन्ते।
तथापि पृथिव्याः असाधारणः धर्मः गन्ध एव। आपः शीतस्पर्शवत्यः आपः ताः द्विविधाः नित्याः अनित्याः च। नित्याः परमाणुरूपाः अनित्याः कार्यरूपाः पुनः त्रिविधाः शरीरेन्द्रियविषयभेदात्। शरीरं वरुणलोके इन्द्रियं रसग्राहकं रसनं जिह्वाग्रवर्ती विषयः सरित्समुद्रादिः। द्रव्येषु द्वितीयं स्थानं भजते जलवाचकम् आपः। जले रूप रस स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह संस्काराः 14 गुणाः वर्तन्ते। तेजः उष्णस्पर्शवत् तेजः तच्च द्विविधं नित्यम् अनित्यं च। नित्यं परमाणुरूपम् अनित्यं कार्यरूपं पुनः त्रिविधं शरीरेन्द्रियविषयभेदात्। शरीरम् आदित्यलोके प्रसिद्धम् इन्द्रियं रूपग्राहकं चक्षुः कृष्णताराग्रवर्ती। विषयः चतुर्विधः भौम दिव्य औदर्य आकरज भेदात्। भौमं वन्यादिकम् अबिन्धनं दिव्यं विद्युतादि। भुक्तस्य परिमाणहेतुः औदर्यम् आकरजं सुवर्णादि। द्रव्येषु तृतीयस्थानं तेजसः दत्तं भवति। रूपस्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व द्रवत्व संस्काराः 11 गुणाः तेजसः। वायुः रूपरहितस्पर्शवान् वायुः सः द्विविधः नित्यः अनित्यः च। नित्यः परमाणुरूपः अनित्यः कार्यरूपः पुनः त्रिविधः शरीरेन्द्रियविषयभेदात्। शरीरं वायुलोके इन्द्रियं स्पर्शग्राहकं त्वक् सर्वशरीरवर्ती। विषयः वृक्षादिकम्पनहेतुः। शरीरान्तःसञ्चारी वायुः प्राणः स च एकः अपि उपाधिभेदात् प्राणापानादिसंज्ञां लभते। द्रव्येषु चतुर्थं स्थानं भजते वायुः। वायुः प्रत्यक्षः प्रत्यक्षस्पर्शाश्रयत्वात् खडवत् इति अनुमाने उद्भूतरूपवत्वम् उपाधित्वेन अवतारयन्ति अन्नभट्टाः। वायुः प्राणः अपानः उदानः समानः व्यानः इति पञ्चधा प्रतिपादिताः। स्पर्शसंख्यापरिमाणपृथक्त्व संयोग विभाग परत्व अपरत्व संस्काराः 9 गुणाः वायोः। इन्द्रियगोचरत्वात् द्रव्येषु पृथिवी जलं तेजः वायुः च मूर्तद्रव्याणि इति कथ्यन्ते। येषां चतुर्णां मेलनेन सृष्टिः सम्भवति। आकाशं शब्दगुणकम् आकाशं तच्च एकं विभु नित्यं च। भाट्टमतानुसारेण शब्दस्य गुणत्वं नाङ्गीकुर्वन्ति भाटाः। तत्खण्डनाय एव आकाशलक्षणे शब्दगुणकम् इति शब्दस्य गुणत्वमपि सूचितं। विभुत्वं नाम सर्वभूतद्रव्यसंयोगित्वं। मूर्तत्वं तावत् परिच्छिन्नपरिमाणत्वं। पृथिव्यप्तेजोवायूनां भूतत्वं मूर्तत्वं च आकाशस्य भूतत्वं मात्रं। मनसः केवलं मूर्तत्वम्। आकाशे शब्दसंख्यापरिमाणपृथक्त्वसंयोगविभागाः इति 6 गुणाः वर्तन्ते। कालः अतीतादिव्यवहारहेतुः कालः स च एकः विभुः नित्यश्च। अन्नभट्टस्य मते भूतभविष्यादिव्यवहारहेतुः कालः भवति। कालः व्यवहारस्य निमित्तकारणं च। यथा आकाशः उपादानकारणं
आदित्यपरिवर्तनोत्पाद्य परत्व अपरत्व समवायिकारणाधारः परत्वापरत्व अनधिकरणं कालः इति सप्तपदार्थे ग्रन्थे कालम् अवतारयति। सूर्यस्य मेरौ परिक्रमणात् उत्पाद्ये भवतः परत्वापरत्वे परत्वापरत्वयोः समवायिकारणं कालपिण्डसंयोगः तस्याधारः स्थानं परत्वापरत्वे मूर्तद्रव्येष्वेव भवतः न अमूर्तेषु कालश्च अमूर्तः तस्मात् तयोः अनधिकरणम् इति। संख्यापरिमाणपृथक्त्वसंयोगविभाग इति पञ्चगुणाः कालस्य। दिक् प्राच्यादिव्यवहारहेतुः दिक् सा च एका नित्या विभ्वी च प्राची उदीची इत्यादि व्यवहाराः दिक् दिशः दत्ताः। सर्वव्यापिनी दिक् एका नित्या च आदित्यसंयोग अनुत्पाद्य परत्वापरत्व असमवायिकारणाधारः परत्वापरत्व अनधिकरणं दिक् इति सप्तपदार्थे ग्रन्थे प्रतिपादितम्। दिक् एकादशविधा ऐन्द्री आग्नेयी याम्या नैऋती वारुणी वायव्या कौबेरी ईशानी नागी ब्राह्मी रौद्री चेति। तत्तत् दिक्पतित्वं सूचयति नाम्नैव प्रत्येका दिक्। दिशः संख्यापरिमाणपृथक्त्वसंयोगविभागाः इति पञ्चगुणाः सन्ति। आत्मा ज्ञानाधिकरणमात्मा स द्विविधः जीवात्मा परमात्मा चेति। तत्र ईश्वरः सर्वज्ञः परमात्मा एक एव। जीवः तु प्रतिशरीरं भिन्नः विभुः नित्यः च। न्यायवैशेषिकमतानुसारेण आत्मा द्रव्यमेव। परमात्मा तु सर्वसामर्थ्यवान् सर्वज्ञः सर्वदुःखरहितश्च भवति। भूनगादिकर्तृत्वेन ईश्वरः अनुमीयते। किन्तु परशरीरे परानुभूतार्थानाम् अन्यशरीरस्थस्य स्मरणं न सम्भवति। यदि भिन्ने शरीरे आत्मा एक एव तर्हि इदं न सम्भवति। एवं जीवात्मनः नानात्वं सिद्ध्यति। आत्मत्वसामान्यवान् बुद्धिगुणाश्रयः आत्मा इति लक्षणान्तरम् आत्मनः दत्तं दृश्यते सप्तपदार्थीकारेण। संख्यापरिमाण पृथक्त्व विभाग बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म अधर्म संस्काराः चतुर्दश गुणाः आत्मनः सन्ति। मनः सुखादि उपलब्धि साधनम् इन्द्रियं मनः। तच्च प्रत्यात्मनियतत्वात् अनन्तत्वं परमाणुरूपम् अनन्तं परमाणुरूपं नित्यं च। द्रव्येषु अन्तिमं प्रस्तुतं भवति मनः। मनः तु अजातियोगि स्पर्शशून्यं क्रियाधिकरणं मनः इति लक्षणान्तरं शिवादित्येन दत्तं दृश्यते। प्रत्येगात्मनः प्रत्येकं मनः इत्यतः मनसः अनन्तत्वम्। मनः अणुरूपं भवति। यदा तत्पुरीतति नाट्यां प्रविशति तदा सुषुप्ति इति। यदा निस्सरति तदा प्रबोधः च इति नैयायिकानाम् अभिप्रायः। संख्यापरिमाणपृथक्त्वसंयोगादिविभागः परत्व अपरत्व संस्काराः अष्टौ गुणाः
मनसः। एवं द्रव्याणि समाप्तानि गुणविषयादारभ्य श्वः पठामः। धन्यवादः।